नारायणाय परिपूर्णगुणार्णवाय विश्वोदयस्थितिलयो नियतिप्रदाय ज्ञानप्रदाय विबुधासुरसौख्यदुःखसत्कारणाय वितताय नमो नमस्ते। व्यासाय भवनाशाय श्रीशाय गुणराशये हृद्याय शुद्धविद्याय मध्वाय च नमो नमः। अनवद्यात्मतारित्र्यं वादिकद्योतभास्करं विद्यामान्यगुरुं वन्दे विद्याविद्योतभास्वरं। तपत्वाध्याय शुश्रूषा कृष्णपूजारतं मुनिं विश्वेशं इष्टदं वन्दे परिव्राट् चक्रवर्तिनं। श्रीगुरुभ्यो नमः। हरि ओम्। महाभारतस्य शान्तिपर्वणि युधिष्ठिरः शरतल्पे शयानं भीष्माचार्यं पृच्छति। आचार्य, को धर्मः सर्वधर्माणां भवतः परमो मतः? किं जपन् मुच्यते जन्तुः जन्म संसार बन्धनात् इति। आचार्य, सर्वधर्मेषु श्रेष्ठः धर्मः कः? किं जपन् मनुष्यः जन्म संसार बन्धनात् मुक्तो भवति इति पृच्छति। तस्य प्रश्नस्य उत्तरं भीष्मः एवं ददाति। एष मे सर्वधर्माणां धर्माधिकतमो मतः यत् भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा इति। भक्त्या पुण्डरीकाक्षं यः अर्चयति सः एव परमो धर्मः भवति। परमो धर्मः इत्युक्ते सैवेव भवति यत् भक्त्या पुण्डरीकाक्षं विष्णुसहस्रनामादि स्तोत्रैः पारायणं करोति, एतादृशस्तोत्रैः भगवन्तम् अर्चयति, स एव परमधार्मिको भवति, तस्य आचारः एव परमो धर्मो भवति इति। तर्हि भक्त्या पुण्डरीकाक्षस्य अर्चनम् अत्यन्तं श्रेष्ठः धर्मः इति फलति। भक्तिः इत्युक्ते का? परमात्मा भक्तवत्सलः इति कथ्यते। भक्ताः इत्युक्ते भगवतः अतीव प्रियाः। भक्तवत्सलः इति तदर्थमेव तस्य नाम। भक्ताः भगवतः अत्यन्तं प्रियाः। एकस्मिन् सन्दर्भे गुरुशिष्ययोः सम्भाषणम् एवं भवति। गुरुः शिष्यं पृच्छति, शिष्य अस्मिन् जगति महान् पदार्थः कः भवति? शिष्यः वदति, आचार्य, महान् पदार्थः आकाशः भवति इति। तदानीं गुरुः वदति, किं वदति शिष्य भवान्? आकाशं क्षणमात्रे मेघाः आव्रियन्ते, अतः आकाशः श्रेष्ठः इति कथं वदति? शिष्यः तदानीं वदति, ओ एवं खलु, अतः तर्हि आकाशः महान् न, मेघाः महान्तः वर्तन्ते इति। तदानीं गुरुः पुनः वदति, किं वदति भवान् मेघाः महान्तः इति? वायुः क्षणमात्रे मेघान् दूरीकरोति, अतः मेघाः श्रेष्ठाः इति कथं भवान् मनुते इति। तदानीं शिष्यः वदति, तर्हि वायुः श्रेष्ठः इति। पुनः गुरुः वदति, वायुः मेघान् दूरीकरोति, परन्तु पर्वतशिखरादीनां दूरीकर्तुं वायुः शक्नोति वा? वायोः शक्तिरस्ति वा? न। अतः वायुः श्रेष्ठः इति भवान् कथं वदति? तदानीं शिष्यः वदति, तर्हि वायुः श्रेष्ठः न, पर्वतशिखरादयः एव श्रेष्ठाः इति। तदानीं गुरुः वदति, पर्वतशिखरादीन् भूमिः अधः, भूमिः स्वशिरसि धारयति, अतः कथं वा पर्वतशिखरादीनां श्रेष्ठत्वं भवान् मनुते इति। तदानीं शिष्यः वदति, तर्हि भूमिः श्रेष्ठा इति। तदानीं गुरुः पुनः वदति, किं वदति शिष्यः भवान्? आकाशः, आकाशस्य आवरकाः मेघाः, मेघानां दूरीकरणसमर्थः वायुः, वायोः अन्यन्त्रणे वर्तमानाः पर्वतशिखरादयः,
एतादृशानां सर्वेषां धारिका भूमिः एतादृशीं भूमिं पाताले आदिशेषः स्वशिरसि धरति। अतः भूमिः श्रेष्ठा इति भवान् कथं वदति? तदानीं शिष्यः वदति तर्हि आदिशेषः श्रेष्ठः इति। तदानीं गुरुः वदति आकाशः, आकाशानाम् आवरकः मेघः, मेघस्य दूरीकरणसमर्थः वायुः, वायोः अन्यन्त्रणे वर्तमानः पर्वतशिखरादयः, पर्वतशिखरादीनां धारिका भूमिः, भूमेः धारकः आदिशेषः। एष एव ब्रह्माण्डः। एतादृशं ब्रह्माण्डं भगवान् स्व उदरे धारयति। अतः कथं भवान् आदिशेषः श्रेष्ठः इति भावयति इति। तदानीं शिष्यः वदति तर्हि भगवान् श्रेष्ठः इति। तदानीं गुरुः पुनः वदति अहमपि एवमेव चिन्तितवान् आसम् भगवान् श्रेष्ठः इति। परन्तु भगवान् वदति ब्रह्माण्डं यः धारयति सः अहं वर्ते। परम् एतादृशं माम् आकाशः, आकाशत्यावरकः मेघः, मेघत्या दूरीकरणसमर्थः वायुः, वायोः अन्यन्त्रणे वर्तमानः पर्वतशिखरादयः, पर्वतशिखरादीनां धारिका भूमिः, भूमेः धारकः आदिशेषः। एतादृश ब्रह्माण्डस्य धारकः यः अहं वर्ते तादृशं मां भक्तः स्वस्य सूक्ष्मे शरीरे मां धारयति इत्युक्ते ममापेक्षयापि भक्तः श्रेष्ठः। अहं मन्ये ममापेक्षया भक्तः श्रेष्ठः इति भगवान् वदति इति गुरुः वदति। अस्य अर्थः भगवतः अपेक्षया भक्तः श्रेष्ठः इति नार्थः। भक्ताः इत्युक्ते भगवतः अतीव प्रियाः, भगवान् भक्तवत्सलः इत्यर्थः। अतः भक्त्या पुण्डरीकाक्षं भगवन्तं यः अर्चयति स एव परमो धर्मो भवति। का नाम भक्तिः? भक्तिः इत्युक्ते वयं प्रतिदिनं देवालयं गच्छामः, तत्र प्रदक्षिणं कुर्मः। 10 वारं वा 12 वारं वा 18 वारं वा 100 वारं वा प्रदक्षिणकरणेन कीदृशं मनसि भावयित्वा वयं प्रदक्षिणं कुर्मः? भगवतः मूर्तिं कल्पयित्वा प्रदक्षिणं कुर्मः। भवतु भगवतः मूर्तेः कल्पना अत्यन्तम् आवश्यकी भवतु, परन्तु न तावता भक्तिः परिपूर्णा भवति। भक्तिः परिपूर्णा तदैव भवति यदा यादृशं देवं वयं प्रदक्षिणं कुर्मः तादृशदेवस्य गुणानां ज्ञानम् अस्माकम् अत्यन्तम् आवश्यकम्। देवस्य विष्णुदेवस्थानं प्रति गच्छामः। विष्णुः कः? सः अस्माकं रक्षकः, सृष्टिकर्ता, दोषरहितः, गुणपरिपूर्णः, ज्ञानगम्यः, मुक्तप्राप्यः इत्यादीनां भगवतः विष्णोः गुणानां स्मरणं कृत्वा यदा प्रदक्षिणं कुर्मः तदा भक्तिः इति परिपूर्णा भवति। तादृश भक्त्या मूर्तेः कल्पनापेक्षया मूर्तेः गुणानां स्मरणेन यदा प्रदक्षिणं कुर्मः तदानीम् अस्माकं प्रदक्षिणा परिपूर्णा भवति। अस्माकं भक्तिरपि अस्माभिः प्रदर्शिता भवति। तादृश भक्तेः भगवान् सर्वदा प्रसन्नः भवति। भगवान् अस्मान् अनुगृह्णाति इति अत्र न संशयः। अत एव सुधायां टीकाकृत्पादाः भक्तिव्याख्यानम् एवं कृतवन्तः। परमेश्वर भक्तिर्नाम निरवधिक अनंत अनवद्य कल्याण गुणत्वज्ञानपूर्वकः आत्मात्मीयतमस्तवस्तुभ्यो अनेक गुणादिकः अंतराय सहस्रेणापि अप्रतिबद्धः निरंतर प्रेम प्रवाहः। वयम् अस्माकं बन्धूनां समक्षमे अस्माकं बन्धून् अतीव प्रीतिं कुर्मः। अहं मम पत्नीं, मम मातरं, मम पितरं, मम अग्रजान्, मम श्वश्रूम् एवमादीन् बन्धून् यथा प्रीतिं कुर्मः तादृश बन्धूनां प्रीत्यपेक्षया लक्षाधिक प्रीति
प्रीतिं भगवती अस्माभिः प्रीतिः भगवता साकम् अस्माभिः प्रीतिः करणीया तादृशी प्रीतिः भक्तिः इत्युक्तते। भगवता साकं यादृशीं प्रीतिं वयं प्रदर्शयामः तादृशी प्रीतिरेव भक्तिः इति कथ्यते। बन्धूनां प्रीतिः अन्या प्रीतिः, भगवती प्रीतिः अन्या प्रीतिः। भगवती प्रीतिः भक्तिः इति कथ्यते। तादृश भक्तिः अत्यन्तम् आवश्यकी। भक्त्या पुण्डरीकाक्षं भगवन्तं विष्णुं यदा वयं स्मरामः, विष्णोः स्तवनं यदा वयं कुर्मः तदानीं विष्णोः पूर्णानुग्रहः अस्मासु भवति इति उक्त्वा सर्वैः भक्त्या भगवतः आराधनं करणीयम् इति उक्त्वा मम अस्य दिनस्य प्रवचनम् अहं श्रीकृष्णपरमात्मनः सकाशे श्रीकृष्णपरमात्मनः पादोपरि अहं समर्पयामि। श्रीकृष्णार्पणमस्तु।